ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 11 श्लोक 2। मनोज्ञ मनोज्ञ नैश्रेयस नैश्रेयस मनोज्ञ नैश्रेयस मनोज्ञ नैश्रेयस कानन आद्यैः कानन आद्यैः काननाद्यैः काननाद्यैः मनोज्ञ नैश्रेयस मनोज्ञ नैश्रेयस काननाद्यैः काननाद्यैः मनोज्ञ नैश्रेयस काननाद्यैः मनोज्ञ नैश्रेयस काननाद्यैः अनेकवापि अनेकवापि मणिमन्दिरैः च मणिमन्दिरैः च मणिमन्दिरैश्च मणिमन्दिरैश्च अनेकवापि अनेकवापि मणिमन्दिरैश्च मणिमन्दिरैश्च अनेकवापि मणिमन्दिरैश्च अनेकवापि मणिमन्दिरैश्च मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपेमं तम् अनोपेमं तं भवतः निकेतं भवतः निकेतं भवतो निकेतं भवतो निकेतम् अनोपमं तम् अनोपमं तं भवतो निकेतं भवतो निकेतम् अनोपमं तं भवतो निकेतम् अनोपमं तं भवतो निकेतम् मुनीश्वराः मुनीश्वराः प्रापुः अतीतकक्ष्याः प्रापुः अतीतकक्ष्याः प्रापुरतीतकक्ष्याः प्रापुरतीतकक्ष्याः मुनीश्वराः मुनीश्वराः प्रापुरतीतकक्ष्याः प्रापुरतीतकक्ष्याः मुनीश्वराः प्रापुरतीतकक्ष्याः मुनीश्वराः प्रापुरतीतकक्ष्याः मुनीश्वराः प्रापुरतीतकक्ष्याः मुनीश्वराः प्रापुरतीतकक्ष्याः अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः